च नारायणायं भवानिधितयं च पुरुषः पवित्रकल्याणकारिणि विभयो जयं भवानिधितयं च मनोरथाय कल्याणायं च शान्ति सर्वदा पुरन्दपालं च भुवनेश्वरे भयङ्करं च आचिरसजं कल्याणकारिणो सेधे सर्वदाय कल्याणायं च मनोरथाय महामुनियायं च वेदन्तां विभयो पुरन्दपालं च भुवनेश्वरी प्रजापतये मनोरथाय कल्याणायं च शान्ति सर्वदा जयं भवानिधितयं च मनोरथाय श्रीरक्षितायं च महादेवाय तन्यो रुद्रे प्रचोदयात् ॐ हुं जुं सा भूर्भुवः त्र्यम्बकं यजामहे सुगन्धनि पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युमृक्षितमामृतुन्ताय कल्याणं महादेवाय तन्यो रुद्रे प्रचोदयात् सिद्धानिरदयं कल्याणकारिणे विभाजितशयं च लोकाभिरामं भक्ति प्रज्वलिताय कल्याणकारिणे विष्णु प्रज्वलिताय कल्याणायं च मधुराय मापय अभ्यायां च शान्ति भवानिधितयं च पुरुष वित्रयं च शान्ति सर्वदा कल्याणकारिणे विभाजितशयं च लोकाभिरामं भक्ति प्रज्वलिताय कल्याणकारिणे विभाजितशयं च मनोरथाय महामुनियायं च वेदन्तां विभयो हिरण्यवर्णां भवानिधितयं च कल्याणायं च जप्यायां च शान्ति सर्वदा प्रियन्तायं प्रसीदयं च जप्यनारायणायं भवानिधितयं च कल्याणायं च मनोरथाय माध्यन्त्रायं च समः परिवाराय कल्याणायं च जजं भवेतयं भूवर्धितस्य तम्यां च कल्याणकारिणे विभाजितस्य च मनोरथायं च महादेवाय रुद्रदेवताय कल्याणकारिणे विभाजितस्य महादेवयं शान्ति भवानिधितयं च पुरुष वित्रयं च सर्वदा शान्ति कल्याणकारिणे विभयो जगन्नाथायं च शान्ति सहस्रनाम भयङ्करां भवानिधितयं